ॐ निशु शु निनि निशु सु सुसीद सीद सुसुसीद सीद गणपते गणपते सीद सीद गणपते गणपते गणेशो गणेशो गणपते गणपते गणेशो गणेशो त्वां त्वां गणेशो गणेशो त्वां त्वामाहुराहुस्त्वां त्वामाहुः आहुर्विप्रातमं विप्रातममाहुराहुर्विप्रातमम् विप्रातमं कवीनां कवीनां विप्रातमं विप्रातमं कवीनां विप्रातममिति विप्रातमम् कवीनामिति कवीनाम् नृतऋते न नृते ऋते त्वत्त्वतृतऋते त्वत् त्वत्क्रियते क्रियते त्वत्त्वत्क्रियते क्रियते किं किं क्रियते क्रियते किम् किञ्चन चन किञ्चन चनार आरे चन चनारे आरे महा महामार आरे महाम् महामर्कमर्कम् महामहामर्कम् अर्कम् मघवन् मघवन् अर्कमर्कम् मघवन् मघवन् चित्रम् चित्रम् मघवन् मघवन् चित्रम् मघवन्निति मघवन् चित्रमर्चार्च चित्रम् चित्रमर्च अर्चेत्यर्च निशुसीत गणपते गणेशु त्वामाहुर्विप्रातमम् कवीनाम् नृते त्वत्क्रियते किञ्चनारे महामर्कम् मघवन् चित्रमर्च यज्ञेन गातुमप्तुरो विविद्रिरे धियो हिन्वाणा उषिजो मनीषिणाः अभिस्वरा निषदागावस्य व इन्द्रे हिन्वाणाद्रवीणान्यासत इन्द्रश्रेष्ठा नित्य